तृतीय स्कंदः अथ विंशोऽध्यायः 20th chapter from sloka 16. तस्य नाभेन भूत्पद्मम् सहस्रार्कोरुधीरिति सहस्रार्कोरुदीदिति सर्वजीवनिकायौकः सर्वजीवनिकायौकः यत्र स्वयं अभूत्स्वराट् यत्र स्वयम् अभूत्स्वराड् तस्य नाभेरभूत्पद्मौ सहस्रार्कोरुदीदिति सर्वजीवनिकायौको यत्र स्वयम् अभूत्स्वराड् स्वयं अभूत्स्वराट् अभूत्स्वराट् सोऽनुविष्टो भगवता यस्येते सलिलाशये शोकसंस्थां यथा पूर्वम् निर्ममे संस्थया स्वया ससर्जच्छायया विद्याम् ससर्जच्छायया विद्याम् पञ्चपर्वाणमक्रदः तामिश्रम् अन्धतामिश्रम् तामिश्रम् तमो मोहो महातमः तमो मोहो महातपः महातमः ससर्जच्छायया विद्याम् पञ्चपर्वाणमक्रदः तामिश्रम् अन्तदामिश्रम् तमो मोहो महातमः विससर्जात्मनः कायम् नाभिनन्दन्तमोमयम् जगृहुर्यक्षरक्षांसि रात्रिं क्षुत्रित्समुद्भवा क्षुत्रिभ्याम् उपसृष्टास्ते सूत्रत्यामुपसृष्टास्ते तं जग्धुम् अभिदुद्रुवुः मा रक्षतैनं जक्षध्वम् नाम रक्षतैनं जक्षध्वम् मा रक्षतैनं दक्षत्वम् इत्योचुक्षुदृढर्दिताः इत्योचुक्षुदृढर्दिताः
त्रिडिर्दिदाः इच्छुषुत्रिडिर्दिदाः श्रुत्वामुपशिष्टास्ते तं जगदुम् जग्दुम् अभिद्रुदुम् तं जग्धुम् अभिदुद्रुवुः तं जग्धुम् अभिदुब्रुवुः तं दग्धुम् अभिदुद्रुवुः मा रक्षत नाम रक्षणेनं जगत्वमित्युचु मा रक्षतैनं जक्षध्वम् नारक्षतैनं जक्षत्वं नाम रक्षतैनं जक्षत्वम् इत्यूचो इत्यूचुः शुत्रुडर् क्षुद्रिड् क्षुद्रिड् अर्दिताः शुत्रुडर्तिताः मा रक्षतैनं जक्षत्वम् इत्यूचुः शुत्रुडर्तिताः देवस्थानाः संविघ्नः मां जक्षत रक्षत अहो मे यक्ष रक्षांसि प्रजायूयं बभूविथ देवताः प्रभयाय देवदा प्रभयाय दिव्यन् प्रमुखतो सृजत् दीव्यन् प्रमुखतो सृजते ते अहर्षुर्देवयन्तः ते हगाशुर्देवयन्तः विसृष्टां तां प्रभामहः विसृष्टां तां प्रभामकः देवताः प्रभयाय दिव्यन् समुखतो सृजते ते अहर्षुर्देवयन्तः अगाशुर्देवयन्तः विसृष्टां तां प्रभामकः देवो देवान् जघनतः सृजति स्माति लोलुपान् तयेनं लोलुपतया मैथुनायाभिपेदिरे ततो हसन् स भगवान् ततो हसन् स भगवान् असुरैर्विरपत्रपैः अन्वीयमानस्तरसा क्रुद्धो भीतः परापतते ततो हसन् स भगवान् असुरैर्विरपत्रपैः अन्वीयमानस्तरसा क्रुद्धो भीतः परापतते स उपव्रज्य वरदम्
प्रपन्नार्तिहरं हरिम् अनुग्रहाय भक्तानाम् अनुरूपात्मदर्शनम् पाहि मां परमात्मंस्ते आगिमां परमात्मंस्ते आगिमां परमात्मंस्ते रेशनेनासृजं प्रजाः प्रेषणेनासृजं प्रजाः प्रेषणेनासृजं प्रजाः तायिमायभितुं पापा तायिमायभितुं पापा तायिमायभितुं पापा उपाक्रामन्ति मां प्रभो उपाक्रामन्ति मां प्रभो उपाक्रामन्ति मां प्रभो पाहि मां परमात्मंस्ते प्रेषणेनासृजं प्रजाः तायिमायभितुं पापा उपाक्रामन्ति मां प्रभो त्वमेक किल लोकानां इष्टानां क्लेशनाशनः त्वमेक क्लेशदस्तेषाम् अनासन्नपदां तव सोऽवधार्यास्य कार्पण्यम् सोवदार्यास्य कार्पण्यम् सोवदार्यास्य कार्पण्यम् विविक्ताध्यात्मदर्शनः विविक्तात्यात्मदर्शनः विविक्तात्यात्मदर्शनः विमुञ्चात्मतनुं घोराम् विमुञ्चात्मदनुं घोराम् विमुञ्चात्मदनुं घोराम् इत्युक्तो विमुमोचः इत्युक्तो विमुमोचः विमुक्तो विमुमोचः सोवर्तायास्य कार्पण्यम् विविक्तात्मदर्शनः विविक्ताध्यात्मदर्शनः विविक्तात्मदर्शनः विमुञ्चात्मदनुं घोरा इत्युक्तो विमुमोचः तां क्वनच्चरणा भोजा मदविह्वललोचनाम् काञ्चीकलापविलसत् दुकूलच्छन्नरोधसम् अन्योन्यश्लेषयोत्तुङ्ग अन्योनश्लेषयोत्तुङ्ग अन्योनश्लेषयोत्तुङ्ग अन्योन्य श्लेषयोत्तुङ्ग
श्लेषयो तुंग निरन्तरपयोधराम् निरन्तरपयोधराम् सुनासां सुद्विजां स्निग्धहासलीलावलोकनाम् सुनासा सुद्विजा सिक्ता सलीलावलोकना सुनासा सुद्विजा सिद्धः सलीलावलोकना अन्योन्यश्लेषयोत्तुङ्ग निरन्तरपयोधरा सुनासा सुद्विजा सिक्तः स्निग्ध सलीलावलोक सुनासां सुद्विजां स्निग्धहासलीलावलोकनाम् सुनासा सुद्विजा सिक्त स्निग्ध स्निग्ध आमा स्निग्ध स्निग्ध आसलीलावलोकनाम् गुहन्तीं व्रीडयात्मानम् नीलालकवरूथिनीम् उपलभ्यासुराधर्म सर्वे सम्मुमुः स्त्रियम् अहो रूपमहो धैर्यम् अहो रूपमहोदैर्यम् अहो रूपमहोदैर्यम् अहो अस्यानवं वयः अहो अस्यानवं वयः अहो अस्यानवं वयः मध्ये कामयमानानाम् मध्ये कामयमानानाम् अकामेव विसर्पति कामेव विसर्पति कामेव विसर्पति अहो रूपमहो दैत्यम् अहो अस्यानवं वयः मध्ये कामयमानानां कामेव विसर्पति अकामेव विसर्पति कामेव विसर्पति वितर्कयन्तो बहुधा तां सन्ध्या प्रमदाकृतिम् अभिसम्भाव्य विश्वम्बात् पर्यपृच्छन् कुमेधसः कासिकस्यासिरम्भोरु कासिकस्यासिरम्बोरु को वार्तस्तेऽत्र भामिनी को वार्तस्तेऽत्र भामिति को वार्तस्तेऽत्र भामिति भामिनी भामिनि रूपद्रविणपन्येन रूपद्रविणपन्येन दुर्भगान्नो विभादसे दुर्भगान्नो विबाधसे कासिकस्यासिरम्बोरु को वार्तस्तेऽत्र भामिनि रूपद्रविणपन्येन
दुर्भगान्नो विबाधसे या वा विबाधसे काचित् त्वमबलः अबले दृष्ट्या सन्दर्शनं तव सुनोक्षि क्षमानानाम् कन्दुकक्रीडया मनः नैकत्र ते जयति शालिनि पादपद्मम् नैकत्र ते जयति शालिनी पादपद्मम् नैकत्र ते जयति शालिनी पादपद्मम् गृह्णन्त्या मुहुः करतलेन पतत्पतङ्गम् यन्त्यामुः करतलेन पदत्पदङ्गम् यन्त्यामुः करतलेन पदत्पदङ्गम् मध्यं विषीदति बृहत्स्तनभारभीतम् मत्यं विषीदति बृहत्स्तनभारभीतम् मत्यं विषीदति बृहत्स्तनभारभीतम् शान्तेव दृष्टिरमलासु शिखासमूहः शान्तेव दृष्टिरमला सुचिता स मुहुर्मुहुः शान्तेव दृष्टिरमला सुचिता समूहः नैकत्र ते जयति शालिनी पादपद्मम् यन्त्यामुः करतलेन पदत्पदङ्गम् मत्यं विषीदति बृहत्स्तनभारभीतम् शान्तेन दृष्टिरमला शुचिका समूगः इति सायन्तनीं सन्ध्या असुराः प्रमदायति प्रलोभयन्तीं जगृहुः मत्वा मूढधियः स्त्रियम् प्रहस्य भावगम्भीरम् जिघ्रन्त्यात्मानमात्मना जिघ्रन्त्यात्मानमात्मना कान्त्या ससज्ज भगवान् कान्त्या ससर्ज भगवान् गन्धर्वाप्सरसां गणान् गन्धर्वाप्सरसां गणान् प्रगस्य भावगम्भीरं जिघ्रन्त्यात्मानमात्मना कान्त्या ससर्ज भगवान् गन्धर्वाप्सरसां गणान् विससर्ज तनुं तां वै ज्योत्सां कान्तिमतीं प्रियाम् स एव चारदुः प्रीत्या विश्वावसु पुरोगमाः विश्वावसु पुरोगमाः
दृष्ट्वा भूतपिशाचांश्च दृष्ट्वा भूतपिशाचांश्च दृष्ट्वा भूतपिशाचांश्च भगवानात्मतन्द्रिणा भगवान् आत्मतन्त्रिणा दिग्वाससो मुक्तकेशान् दिग्वाससो मुक्तकेशान् वीक्ष्य चामीलयदृशौ वीक्ष्य चामीलयदृशो दृष्ट्वा भूतपिशाचांश्च भगवान् आत्मतन्त्रिणा दिग्वाससो मुक्तकेशान् वीक्ष्य चामीलयदृशौ श्रीहरये नमः। श्रीहरये नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द प्रेमिकेन्द्र सद्गुरु महाराज की जय। जय